Mataji, Kalpana Mataji, you have exactly pasted from Veda base only, no? Not from any other sites. No, Prabhuji, this exactly as I requested, Prabhuji, I messaged you and you advised me this, Prabhuji. So as per your Okay. request, And if you have done that, then there will not be any mistake. yes, Prabhuji. From any other side, there could be mistake. Anyway, Yes, thank you. Hare Krishna. Hare Krishna. We are learning Srimad Bhagavatam. I'm sorry, Prahlada Stuti from Srimad Bhagavatam. We have learned up to 11th verse in the 7th canto, 9th chapter. Today we will learn from the 12th verse onwards. So all of you repeat after me. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Vasudevaya. Tasmat Tasmat Aham Aham Vigata Vigata Viklavaha Viklavaha Ishwarasya Ishwarasya Sarva Atmana Sarvahatmana Mahi Mahi Grunami Grunami Yatha Manisham Yatha Manisham Nichaha Nichaha Ajaya Ajaya Guna Visargam Gunavisargam Pravishtaha Anupravishtaha Puyeta Puyeta Yena Yena Hi Hi Puman Puman Anuvarnitena. Anuvarnitena. Let us see the translation. Therefore, Prahlad Maharaj says, although I was born in a demonic family, I may without a doubt offer prayers to the Lord with full endeavor as far as my intelligence allows. Anyone who has been forced by ignorance to enter the material world may be purified of material life if he offers prayers to the Lord and hears the Lord's glories. Let us learn the shloka. In the prose mode, line by line. Tasmad aham vigata viklava ishwarasya. Even the prose mode, we will say twice. Thoda sa tough hai, each of the lines in the Prahlad Stuti. Tasmad aham vigata viklava ishwarasya. Tasmat aham vigata viklava ishwarasya Sarvatmana mahi grunami yatha manisham. Sarvatmana mahi yatha manisham. Sarvatmana mahi grunami yatha manisham. Sarvatmana mahi yatha manisham. Nicho jaya guna visargam anupravishtaha. Nicho jaya Nicho jaya guna visargam anupravishtaha. Nicho jaya gunavisargam Anupravishtaha. Puyeta yena hi puman anuvarnitena. Puyena Puman anuvarnitena. anuvarnitena.
पूयेत येन हि पुमान् अनुवर्णितेन हि पुमान् अनुवर्णितेन दो लाइन तस्माद् अहं विगत विक्लव ईश्वरस्य सर्वात्मना महि गृणामि यथा मनीषम् तस्मात् अहं विगत ईश्वरस्य सर्वात्मनामहि गृणामि यथा मनीषम्. Listen carefully and repeat also attentively. Don't make mistakes as far as possible. Tasmad aham vigata viklava ishwarasya sarvatmanamahi grunami yatha manisham. तस्मात् तस्मादहं विगत ईश्वरस्य सर्वात्मनामहि यथा मनीषम्. नीचो जया गुण विसर्गम अनुप्रविष्टः पूयेत येन हि पुमान् अनुवर्णितेन नीचो जया गुणविसर्गम् अनुप्रविष्टः पूयेत येन हि अनुवर्णितेन नीचो जया गुण विसर्गम अनुप्रविष्टः पूयेत येन हि पुमान् अनुवर्णितेन नीचो जया गुणविसर्गमुप्रविष्टः हि पुमान् अनुवर्णितेन. पूरा श्लोक तस्माद् अहं विगत विक्लव ईश्वरस्य सर्वात्मना महि गृणामि यथा मनीषम् नीचो जया गुण विसर्गम अनुप्रविष्टः पूयेत येन हि पुमान् अनुवर्णितेन तस्मादहं विगत तस्माद् अहं विगत विक्लव ईश्वरस्य सर्वात्मना महि गृणामि यथा मनीषम् नीचो जया गुण विसर्गम अनुप्रविष्टः पूयेत येन हि पुमान् अनुवर्णितेन तस्मादहं विगत ईश्वरस्य सर्वात्मनामहि गृणामि यथा अनुवर्णितेन. Let us learn in the tune. Trishtat Chandas. तस्माद् अहं विगत विक्लव ईश्वरस्य तस्माद् अहं विगत विक्लव ईश्वरस्य सर्वात्मना महि गृणामि यथा मनीषम् सर्वात्मना महि गृणामि यथा मनीषम् नीचो जया गुण विसर्गम अनुप्रविष्टः नीचो जया गुण विसर्गम अनुप्रविष्टः
पूयेत येन हि पुमान् अनुवर्णितेन पूयेत येन हि एतयेनायिपुमान् अनुवर्णितेन पूयेत येन हि पुमान् अनुवर्णितेन पूयेत येन हि एतयेनायिपुमान् अनुवर्णितेन 2 lines. तस्माद् अहं विगत विक्लव ईश्वरस्य सर्वात्मना महि गृह्णामि यथा मनीषम् तस्मादहं तस्मादहं विगत विक्लव ईश्वरस्य सर्वात्मना गृह्णामि यथा यथा मनीषम् तस्मात् अहं विगत विक्लव ईश्वरस्य सर्वात्मना महि गृह्णामि यथा मनीषम् तस्मादहं विगत तस्मादहं विगत विकल्प ईश्वरस्य ईश्वरस्य सर्वात्मना हि गृह्णामि सर्वात्मना यथा यथा मनीषम् मनीषम् नीचो जया गुण विसर्गम अनुप्रविष्टः पूयेत येन हि पुमान् अनुवर्णितेन नीचो जया जय गुणां विसर्गम् अनुप्रविष्टः एतयेन हि अनुवर्णितेन नीचो जया गुण विसर्गम अनुप्रविष्टः पूयेत येन हि पुमान् अनुवर्णितेन नीचो जया निचोधया गुणविसर्गम् अनुप्रविष्टः पूयेतयेनाहि पुमान् अनुवर्णितेन पूरा श्लोक तस्माद् अहं विगत विक्लव ईश्वरस्य सर्वात्मना महि गृह्णामि यथा मनीषम् नीचो जया गुण विसर्गम अनुप्रविष्टः पूयेत येन हि पुमान् अनुवर्णितेन तस्मादहं विगत विकल्प ईश्वरस्य गृह्णामि सर्वात्मानमयि यथा गृह्णामि यत मनीषम् बोधय गुणविसर्गम् अनुप्रविष्टः तस्मात् अहं विगत विक्लव ईश्वरस्य सर्वात्मना महि गृह्णामि यथा मनीषम् नीचो जया गुण विसर्गम अनुप्रविष्टः पूयेत येन हि पुमान् अनुवर्णितेन तस्मादहं विगत विकल्प ईश्वरस्य सर्वात्मानमहि गृह्णामि यत मनीषम् बोधय गुणविसर्गम् पूयतेनायि पुमाननुवर्णितेन Verse number 13. सर्वे हि अमी विधिकराः तव सत्वधाम्नः ब्रह्म आदयः वयम् इव ईश न च उद्विजन्तः क्षेमाय भूतये उत आत्मसुखाय च अस्य
च विक्रीडितं विक्रीडितं भगवतः भगवतः रुचिर रुचिर अवतारैः. अवतारैः. Translation: O my Lord, all the demigods, headed by Lord Brahma, are sincere servants of your Lordship, who are situated in a transcendental position. Therefore, they are not like us, Prahlada and his father, the demon Hiranyakashipu. Your appearance in this fearsome form is your pastime for your own pleasure. Such an incarnation is always meant for the protection and improvement of the universe. Let us learn line by line in the prose mode. Sarve hyami vidhikaras tava satvadhamnaha. सर्वे विधिकरास्तव सत्त्वधाम्नः सर्वे ह्यमि विधिकरास् तव सत्त्वधाम्नः. सर्वे ह्यमि विधिकरास्तव सत्त्वधाम्नः ब्रह्मादयो वयम् इवेश न चोद्विजन्तः. ब्रह्मादयो वयम् ब्रह्मादयो वयम् इवेश न चोद्विजन्तः. ब्रह्मादयो वयम् इवेश न चोद्विजन्तः क्षेमाय भूताय उतात्म सुखाय चास्य. हेमाय भूताय सुखाय क्षेमाय भूतय क्षेमाय भूतय उतात्म सुखाय चास्य. क्षेमाय भूतय सुखाय चास्य विक्रीडितं भगवतो रुचिरवतारैः. विक्रीडितं भगवतो अवतारैः विक्रीडितं भगवतो रुचिरवतारैः. विक्रीडितं भगवतो रुचिरवतारैः दो लाइन. सर्वे ह्यमि विधिकरास्तव सत्त्वधाम्नः. ब्रह्मादयो वयम् इवेश न चोद्विजन्तः. सर्वे ह्यमि विधिकरास्तवधाम्नः ब्रह्मादयो वयम् सर्वे ह्यमि विधिकरास्तव सत्त्वधाम्नः. ब्रह्मादयो वयम् इवेश न चोद्विजन्तः. सर्वे ह्यमि विधिकरास्तवधाम्नः ब्रह्मादयो क्षेमाय भूताय उतात्म सुखाय चास्य. I am in the 2 lines mode, no? Yes, Prabhuji. क्षेमाय भूतय उतात्म सुखाय चास्य. विक्रीडितं भगवतो रुचिरवतारैः. हेमाय भूताय विक्रीडितं भगवतो क्षेमाय भूतय
उतात्मसुखाय चास्य विक्रीडितं भगवतो रुचिरवतारैः क्षेमाय भूतय उतात्मसुखाय चास्य विक्रीडितं भगवतो रुचिरवतारैः। पूरा श्लोक। सर्वे ह्यमि विधिकरास्तव सत्वधाम्नः ब्रह्मादयो वयम् इवेश न चोद्विजन्तः क्षेमाय भूतय उतात्मसुखाय चास्य विक्रीडितं भगवतो रुचिरवतारैः सर्वे ह्यमि विधिकरास्तव विधिकरास्तव सत्वधाम्नः सत्वधाम्नः ब्रह्मादयो वयं न चोद्विजन्तः क्षेमाय भूतय चास्य क्रीडितं भगवतो रुचिरवतारैः। One more time. सर्वे ह्यमि विधिकरास्तव सत्वधाम्नः ब्रह्मादयो वयम् इवेश न चोद्विजन्तः क्षेमाय भूतय उतात्मसुखाय चास्य विक्रीडितं भगवतो रुचिरवतारैः सर्वे ह्यमि विधिकरास्तव सत्वधाम्नः ब्रह्मादयो वयम् इवेश न क्षेमाय भूतय चास्य क्रीडितं भगवतो रुचिरवतारैः। This shloka in the tune we will learn next class. Now I will revise the 12th verse which we have learned. All of you attend. Tasmat aham vigata viklava ishwarasya sarvatmana mahi grunami yatha manisham नीचो जया गुण विसर्गम अनुप्रविष्टः पूयेत येन हि पुमान् अनुवर्णितेन. All of you repeat after me. Hare Krishna, Hare Krishna, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. राम राम